श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलम्। नागयज्ञोपवीदाय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। एववक्त्राय चेन्द्रादिवन्दिताय चितात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रात क्षिप्तामृतघटाय च शूरवृन्दनिःसेव्याय चेष्टादायस्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानन्तरानन्तो नायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षाय सुतायास्तु मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टापापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हर्षणने मङ्गलं विघ्नराजाय विघ्नहर्तयेस्तु मङ्गलम्। श्लोककाष्ठमिदं पुण्यं मङ्गलप्रदमार्धरात् पाठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणेशमङ्गलाष्टकं सम्पूर्णम्।